अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। तद्दिव्यमव्ययं धाम सारस्वतमुपास्महे यत्प्रसादात् प्रलीयन्ते मोहान्धतमसश्छटाः। अहन्तु विद्वान् डॉक्टर टी वी सत्यनारायणः, अलङ्कारव्याकरणशास्त्रविद्वान्, संस्कृतकोविदः, निवृत्तः उपनिर्देशकः, निवृत्तः गौरवसलहागारः, प्राच्यविद्यासंशोधनालयः, मैसूरुविश्वविद्यानिलयः, मैसूरु। अयि भोः मान्याः सहृदयाः श्रोतारः, अहमद्य सुधर्मा संस्कृतदिनपत्रिकायाः साप्ताहिक उपन्यासमालिकायां परिसंरक्षणेन सर्वसंरक्षणम् इति विषयमधिकृत्य यत्किञ्चित् वक्तुम् अभिलषामि। अयि भोः मान्याः, पृथिव्यप्तेजो वायुवाकाशैः पञ्चभूतैः समग्रमिदं व्याप्तमस्ति। अस्मिन् विश्वे मनुष्याः, प्राणिनः, पक्षिणः, सरीसृपाः, वृक्षाः, लताः, गुल्मानि, चराचरात्मकवस्तूनि च निबिडानि सन्ति। पृथिवी विशाला सती सर्वेषां जीविनाम् आधारतमा अस्ति। चराचरात्मकजीविनः पदार्थाश्च भूमावेव वर्तन्ते। मनुष्याः, प्राणिनः, सरीसृपाः, वृक्षादयः पृथिव्यामेव सन्ति। पर्वताः, शैलाः बहवः अत्र वर्तन्ते। मृत्पाषाणादयः पृथिव्यां व्यापृताः। भूम्यधः खनिजाः, रत्नानि, जलानि विद्यन्ते। पर्वतशिखरेभ्यः समुद्भूताः अनेकाः नद्यः अधः प्रसृताः भूमेः उपरि प्रवहन्त्यः जीविनाम् आहारपानार्थम् उपकुर्वाणाः अन्ते समुद्रं प्रविशन्ति। अनेके समुद्राः भूमिं परितः व्याप्ताः। जलं भूमिं परितः उपरियश्च वर्तते। आकाशात् मेघैः स्रावितानि जलानि वृष्टिरूपेण भूमिं पतन्ति। पर्वतशैलशिखरेभ्यः पतन्ति जलानि गर्तेषु सरोवरेषु पूरितानि भवन्ति। तदा ते तडागाः सरोवराः इति कथ्यन्ते। भूम्यन्तस्थितं जलं जनाः भूमिं खनित्वा उपरि गृह्णन्ति। एतत् कूपजलं। भूम्यन्तस्थितं जलं भूम्यधः प्रवहद् यत्र भूमिपटलाः रन्ध्रयुताः तदा तद्रन्ध्रात् जलम् उपरि स्रवति। एतत् स्वयंजं जलम्। एवं जलं वृष्टि, समुद्र, तडाग, सरोवर, गर्त, कूपं स्वयंजादि रूपैः नानाविधमस्ति। एतत् सर्वं भूमावेव दृश्यन्ते। भूमेरुपरि आकाशो वर्तते। तत्र सर्वत्र वायुः प्रवहति। आकाशे सूर्यचन्द्रनक्षत्रादयः तेजप्रकाराः वर्तन्ते। एतैः जीविनां तेजः प्रकाशश्च लभ्येते। आकाशे शब्दः तरङ्गवत् प्रसरति। सर्वे जीविनः भूमावेव निवसन्ति। मनुष्याः गृहान् निर्माय तत्र वसन्ति। प्राणिनः, वन्यजीविनः अरण्येषु निवसन्ति। सरीसृपाः बिलेषु, पक्षिणः वृक्षाणां शाखासु नीडानि निर्माय तेषु नीडेषु जलचराः जलान्तः निवसन्ति। भूमौ सस्यानि रोहन्ति। वृक्षेषु लतासु फलानि फलन्ति। मनुष्याः इतरे जीविनः स्वस्वदेहरक्षणाय वर्धनाय च आहारपदार्थान् खादन्ति। सस्याहारिणः सस्यानि, फलानि, धान्यानि भक्षयन्ति। मांसाहारिणः प्राणिनां मांसानि खादन्ति। वन्यजीविनः व्याघ्रादयः
हिंस्रजन्तवः साधून् प्राणिनः हत्वा तेषां मांसानि खादन्ति। सरीसृपादयः कृमिकीटान्, जलचराः जले स्थितान् कृमिकीटान् खादन्ति। एवं सर्वे जीविनः स्वरक्षणाय आहारान् आश्रित्य सन्ति। एते आहाराः शुद्धाः रसयुताः भवेयुः। शुद्धरसयुताहारसेवनया जीविनः नीरोगाः सुदृढाः भवन्ति। कलुषिताहारसेवनेन रोगाः सम्भवन्ति। रोगपीडिताः जनाः अतीव क्लेशान् अनुभवन्ति। शुद्धभूमौ रोहिताः वृक्षादयः शुद्धसस्यानि, शुद्धफलानि, शुद्धपर्णानि च दास्यन्ति। शुद्धान्येतानि जनाः खादित्वा वर्धन्ते। शुद्धजलसेवनेन शुद्धवायुसेवनेन च शरीरम् अनामयं भवति। कलुषितपदार्थ-विषपदार्थमिश्रितजलसेवनेन रोगाः प्रादुर्भवन्ति। रोगैः शरीरं दुर्बलं सत् कदाचित् प्राणाः अपि शरीरात् निर्गच्छेयुः। अतः शुद्धाहारसेवनं शुद्धवायुसेवनं च अत्यवश्यकम्। निर्मलरवश्रवणेन शरीरे उत्साहः सञ्जायते, रोगाः अपगच्छन्ति, देहे प्रसन्नता च समुद्भवति। स्वच्छपरिसरे वासः करणीयः। स्वच्छं जलं पिबेत्, स्वच्छवायुं सेवेत। शुद्धान् रसयुतान् सत्त्वयुतान् आहारपदार्थान् जनाः खादेयुः। मोहककलरवश्रवणेन देहे आरोग्यं वर्धते, रोगाः दूरीभवन्ति। स्वच्छहरितपरिसरपदार्थदर्शनेन नयनाभ्यां हितं भवति, शरीरे कान्तिः अधिकाः भवति। एवं स्वच्छरसयुतसत्त्वयुत आहार वायु तेजप्रकाशशब्दसेवनैः मनुष्यादयः जीविनः सर्वदा उत्साहिनः, निरोगाः, निरुपद्रवाः, कर्मठाः, सदृढाः भवन्ति। अतः परिसरः शुद्धः भवेत्। निर्मले परिसरे जीवनयापनेन जनाः आरोग्यवन्तः, सशक्ताः, उत्साहशालिनः, दान्ताः, शान्ताः, सन्तुष्टाः भवन्ति। पर्यन्तभूः परिसरः इति अमरकोशे द्वितीयकाण्डे भूवर्गे कथितमस्ति। यत्र वयं निवसामः तत्परितः विद्यमानः भूभागः पर्यन्तभूः भवति। अस्मान् परितः भूप्रदेशः तत्रस्थाः जलाशयाः, शैलाः, उद्यानानि, कूपाः, अरण्यानि, नद्यः, मार्गाः सर्वेपि निर्मलाः भवेयुः। शुद्धपरिसरे वासः, शुद्धवायुसेवनं, शुद्धाहारसेवनं सर्वेषां हिताय भवति। जीवसङ्कुलस्य अपेक्षितपदार्थेषु जलम्, आहारः, वायुः, शब्दः इत्येते सर्वे अधुना मलिनाः सन्ति। अधिकजनसङ्ख्याकारणेन जनवसतये अरण्यानि प्रनष्टानि। सस्यरोहकाः केदाराः वसतिभूभागाः अभूवन्। आधुनिकोद्यमस्थापनाय भूभागाः कवलिताः। ग्रामप्रदेशा अपि नगरप्रदेशा भवन्तः सन्ति। भूमिः एकैव। मनुष्यः आत्मनः सुखाय परिसरभूमिं प्रदूषयन्नस्ति। जनाः स्वेषाम् आहारार्थं प्राणिनः, पक्षिणः घ्नन्ति। वैज्ञानिकजीवनसाधनाय, कृषिकर्मणे, गृहनिर्माणाय, सेतुबन्धाय, जलाशयनिर्माणाय, मार्गरचनायै च काननानि जनाः नाशयन्तः सन्ति। भूमण्डलक्षेमं विस्मृत्य स्वहिताय, स्वसुखाय मनुष्याः प्रकृतिसम्पदां प्रणाशने निरताः सन्ति। मनुष्याणाम् अत्याशाभिः पञ्चभूतानि मलिनानि समभवन्। बृहदुद्यमयन्त्रागारेभ्यः बहिरागतैः सततं मार्गेषु सञ्चरद्भ्यः अगणितवाहनेभ्यः निर्गतैश्च धूमैः वायुः मलिनः सम्पन्नः। यन्त्रागारेभ्यः बहिः
ನಿರ್ಗಚ್ಚತೆ ರಾಸಾಯನಿಕವಸ್ತುಯುಕ್ತಂ ಕಲುಷಿತಂ ಜಲಂ ನದೀಂ ತಟಾಕಂ ಜಲಾಶಯಂಚ ಗಚ್ಚತಿ ಏತೇನ ಪಾನಜಲಂ ಮಲಿನಂ ಭವತಿ ಬೃಹತ್ಸು ನಗರೇಷು ಕಶ್ಮಲಯುಕ್ತಂ ಜಲಂ ಸರ್ವಂ ನಲಿಕಾಭಿಃ ಅಲ್ಪಕುಲ್ಯಾಭಿಃ ನದೀಂ ಸಾಗರಂಚ ಪ್ರವಹತಿ ಯಂತ್ರಾಗಾರ ವಾಹನಾನಾಂ ಕರ್ಕಶ ಶಬ್ದೈಃ ಗಗನಂ ಸರ್ವದಾ ಪ್ರದೂಷಿತಂ ಭವತಿ ರಾಸಾಯನಿಕ ವಸ್ತುಭಿಃ ಕೀಟನಾಶಕ ಔಷಧೈಶ್ಚ ಆಹಾರ ಪದಾರ್ಥಾಃ ವಿಷಮಯಾಃ ಸಂಜಾತಾಃ ಕೃಷ್ಯರ್ಥಂ ಉಪಯುಜ್ಯಮಾನಾಃ ಕ್ಷೇತ್ರಭೂಮಯಃ ಅಪಿ ಅಸಾರ ರಾಸಾಯನಿಕ ವಸ್ತು ಸಂಪರ್ಕೇನ ವಿಷಯುಕ್ತಾಃ ಸಂಪನ್ನಾಃ ಕೃತಕಾಹಾರ ಪದಾರ್ಥಾನ್ ಯೋಗ್ಯಾಹಾರ ಪದಾರ್ಥೈಃ ಸಮ್ಮಿಶ್ರ್ಯ ವಣಿಜಃ ವಿಕ್ರೀಣಂತಿ ಪದಾರ್ಥಾನ್ ಅನುಪಯುಕ್ತ ಪ್ಲಾಸ್ಟಿಕ್ ಪ್ರಭೃತೀನಿ ವಸ್ತೂನಿ ಜನಾಃ ಸರ್ವತ್ರ ಪ್ರಕ್ಷಿಪಂತಿ ಅಣುವಿಕರಣಾದಿಭಿಃ ಅಪಿ ಪರ್ಯಂತಭೂಮಯಃ ಸತತಂ ಕಲುಷಿತಾಃ ಭವಂತ್ಯಃ ದೃಶ್ಯಂತೆ ಏವಂ ಭೂಮಾಲಿನ್ಯ ಶಬ್ದಮಾಲಿನ್ಯ ವಾಯುಮಾಲಿನ್ಯಾನಿ ಸತತಂ ಭವಂತಿ ಸಂತಿ ಕೀಟನಾಶಕೌಷಧೈಃ ಪ್ಲಾಸ್ಟಿಕ್ ಪ್ರಭೃತಿಭಿಃ ಜೀವನನಾಶಕವಸ್ತುಭಿಃ ಅಣುವಿಕರಣಾದಿ ಕಿರಣಪ್ರಸರಣೈಶ್ಚ ಭೂಮಿಃ ವಾಯುಃ ಜಲಂ ಆಕಾಶಶ್ಚ ಮಲಿನಾಃ ಸಂಭೂತಾಃ ಏತೈಃ ಕಾರಣೈಃ ಮನುಷ್ಯಜೀವನಂ ಅಸಹನೀಯಂ ದುರ್ಭರಂ ಕ್ಲೇಶಯುತಂ ರೋಗಯುತಂ ದುಃಖಸಂಯುತಂ ಕಷ್ಟದಾಯಕಂಚ ವರ್ತತೆ ಅತಃ ಜೀವಿಕುಲಕಲ್ಯಾಣಾಯ ಸರ್ವೇ ಪರಿಸರಾನ್ ಸಂರಕ್ಷೇಯುಃ ಪ್ರತ್ಯೇಕಂ ಜನಃ ಪ್ರಬುದ್ಧಃ ಸನ್ ನಿರ್ಮಲಂ ಜೀವನಂ ಕರ್ತುಂ ಕಟಿಬದ್ಧೋ ಭವೇತ್ ಅರಣ್ಯ ವಿನಾಶಂ ನ ಕದಾಪಿ ಕುರ್ಯುಃ ಜನಾಃ ವೃಕ್ಷಾನ್ ಆರೋಪಯೇಯುಃ ಕೃಷಿಭೂಮೀಃ ಕೃಷ್ಯರ್ಥಮೇವ ಸಂರಕ್ಷೇಯುಃ ಜಲಾಕರಾನ್ ಸರ್ವದಾ ಸ್ವಚ್ಛಾನ್ ಸ್ಥಾಪಯೇಯುಃ ವ್ಯರ್ಥ ಪದಾರ್ಥಾನ್ ಅಪ್ರಯೋಜಕ ಪದಾರ್ಥಾಂಶ್ಚ ಪುನರುಪಯೋಗಾಯ ಸ್ವೀಕರ್ತುಂ ನೂತನಾನ್ ಉಪಾಯಾನ್ ಆಲೋಚಯೇಯುಃ ಬೃಹದುದ್ಯಮ ಯಂತ್ರಾಗಾರ ಸ್ಥಾಪನಾನಿ ನ ಭವೇಯುಃ ಬೃಹತ್ಯಃ ಸೇತವಃ ಬೃಹತಃ ಜಲಾಶಯಃ ನೈವ ನಿರ್ಮಾತವ್ಯಾಃ ಖಾದ್ಯವಸ್ತುಷು ಪೇಯಜಲೇಷು ಚ ಕೀಟನಾಶಕವಸ್ತೂನಾಂ ರಾಸಾಯನಿಕವಸ್ತೂನಾಂಚ ಉಪಯೋಗಾಃ ಅಲ್ಪೀ ಭವೇಯುಃ ಜನಸಂಖ್ಯಾ ನಿಯಂತ್ರಣಂ ಅತ್ಯವಶ್ಯಕಂ ವಾಯುಮಾಲಿನ್ಯ ಜಲಮಾಲಿನ್ಯ ಪರಿಸರ ಮಾಲಿನ್ಯ ಶಬ್ದ ಮಾಲಿನ್ಯ ನಿಯಂತ್ರಣಾನಿ ಜನೈರಪಿ ಕರ್ತವ್ಯಾನಿ ತದಾ ಪರಿಸರ ಸಂರಕ್ಷಣಂ ಸರ್ವಜನ ಸಂರಕ್ಷಣಂ ಸರ್ವಜೀವಿ ಸಂರಕ್ಷಣಂಚ ಭವತಿ ಖಲು ಅತಃ ಸರ್ವೇ ಜನಾಃ ಪರಿಸರ ಸಂರಕ್ಷಣ ಕರ್ಮಸು ಜಾಗರೂಕಾಃ ಭವೇಯುಃ ಅಸ್ಮಿನ್ ದಿನೆ ವಯಂ ಸರ್ವೇ ಅಪಿ ಏವಮೇವ ಚಿಂತಯಂತಃ ಅಸ್ಮಾಕಂ ದೇಶಸ್ಯ ಅಸ್ಮಾಕಂ ದೇಶಂ ಪರಿತಃ ವಿದ್ಯಮಾನಾನಾಂ ಸರ್ವೇಷಾಂ ಪದಾರ್ಥಾನಾಂ ವಿದ್ಯಮಾನಾನಾಂ ಸರ್ವೇಷಾಂ ಜಲಾನಾಂ ವಿದ್ಯಮಾನಾನಾಂ ಸರ್ವೇಷಾಂ ಜನಾನಾಂಚ ರಕ್ಷಣಾಯ ಪರಿಸರ ಸಂರಕ್ಷಣಂ ಕೃತ್ವ ವಯಂ ಸರ್ವೇ ದೇಶಸ್ಯ ಸಂವರ್ಧನಾಯ ದೇಶೇ ಸ್ಥಿತಾನಾಂ ಜನಾನಾಂ ಸಂವರ್ಧನಾಯ ಚ ಸರ್ವೇ ಪ್ರಯತ್ನಶೀಲಾಃ ಭವೇಯುಃ ಇತ್ಯೇವ ಸದಾಶಯಃ ಇತಿ ಶಂ